हिमालय उवाच त्वं ब्रह्मा सृष्टिकर्ता च त्वं विष्णुः परिपालकः त्वं शिवः शिवदूनन्तः सर्वसंहारकारकः त्वमीश्वरो गुणातीतो ज्योतिरूपः सनातनः प्रकृतः प्रकृतीशश्च प्राकृतः प्रकृतेः परः नानारूपविधाता त्वं भक्तानां जानहेतवे येषु रूपेषु यत्प्रीति तत्तद्रूपं बिभर्षि च सूर्यास्त्वं सृष्टिजनकाधारः सर्वतेजसां सोमस्त्वं सस्यपाता च सततं शीतरश्मिना वायुस्त्वं वरुणस्त्वं च त्वमग्निः सर्वदाहकः इन्द्रस्त्वं देवराजश्च काली मृत्युर्यमस्तथा मृत्युञ्जयो मृत्युमृत्युः कालकालो यमान्तकः वेदस्त्वं वेदकर्ता च वेदवेदाङ्गपारगः विदुषां जनकस्त्वं च विद्वांश्च विदुषां गुरुः मन्त्रस्त्वं हि जपस्त्वं हि तपस्त्वं तत्फलप्रदः वाक्त्वं वागददेवस्त्वं तत्कर्ता तद्गुरुस्त्वयम् अहो सरस्वती बीजं कस्त्वां स्तोतुं महेश्वरः इत्येवमुक्त्वा शैलेन्द्रसस्तौ धृत्वा पदाम्बुजम् इत्येवमुक्त्वा शैलेन्द्रसस्तौ धृत्वा पदाम्बुजम् तदुवाच तमाबोध्य चावरुह्य वृषाच्छिवः स्तोत्रमेतन्महापुण्यं त्रिसंज्ञं यःपठे नरः मुच्यते सर्वपापेभ्यो भयेभ्यश्च भवार्णवे अपुत्रो लभते पुत्रं मासमेकं पठेत् यदि भार्याहीनो लभे भार्यां सुशीलां सुमनोहरम् चिरकालगतं वस्तु लभते सहसा ध्रुवं राज्यभ्रष्टो लभेत् राज्यं शङ्करस्य प्रसादतः कारागारे श्मशाने च शत्रुगस्तेति सङ्कटे गभीरेति जनाकीर्णे भग्नपूते विषादने रणमध्ये महाभीतौ हिंस्रजन्तु समन्विते सर्वतो मुच्यते स्तुत्वा शङ्करस्य प्रसादतः शङ्करस्य प्रसादतः इति श्रीब्रह्मवैवर्ते महापुराणे श्रीकृष्णजन्मखण्डे हिमालयकृत शिवस्तोत्रं सम्पूर्णम्। हिमालय उवाच त्वं ब्रह्मा सृष्टिकर्ता च त्वं विष्णुः परिपालकः त्वं शिवः शिवदूनन्तः
सर्वसंहारकारकः त्वमीश्वरो गुणातीतो ज्योतिरूपः सनातनः प्रकृतः प्रकृतीशश्च प्राकृतः प्रकृतेः परः नानारूपविधातात्वं भक्तानां ज्ञानहेतवे येषु रूपेषु यत्प्रीति स्तत्तद्रूपं विवर्षे च सूर्यास्त्वं सृष्टिजनकाधारः सर्वतेजसां सोमस्त्वं सस्यपाता च सततं शीतरश्मिना वायुस्त्वं वरुणस्त्वं च त्वमग्निः सर्वदाहकः इन्द्रस्त्वं देवराजश्च काले मृत्युर्यमस्तथा मृत्युञ्जयो मृत्युमृत्युः कालकालो यमान्तकः वेदस्त्वं वेदकर्ता च वेदवेदाङ्गपारगः विदुषां जनकस्त्वं च विद्वां च विदुषां गुरुः मन्त्रस्त्वं हि जपस्त्वं हि तपस्त्वं तत्फलप्रदः वाक्त्वं वागददेवस्त्वं तत्कर्ता तद्गुरुस्त्वयम् अहो सरस्वती बीजं कस्त्वां स्तोतुं महेश्वरः इत्येवमुक्त्वा शैलेन्द्रसस्तौ धृत्वा पदाम्बुजम् इत्येवमुक्त्वा शैलेन्द्रसस्तौ धृत्वा पदाम्बुजम् तदुवाच तमाबोध्य चावरुह्य वृषाच्छिवः स्तोत्रमेतन्महापुण्यम् त्रिसंज्ञं यप्पटे नरः मुच्यते सर्वपापेभ्यो भयेभ्यश्च भवार्णवे अपुत्रो लभते पुत्रं मासमेकं पटेत् यदि भार्याहीनो लभे भार्यां सुशीलां सुमनोहरम् चिरकालगतं वस्तु लभते सहसा ध्रुवं राज्यभ्रष्टो लभेत् राज्यं शङ्करस्य प्रसादतः कारागारे श्मशाने च शत्रुगस्तेति सङ्कटे गभीरेति जनाकीर्णे भग्नपूते विषादने रणमध्ये महाभीतौ हिंस्रजन्तु समन्विते सर्वतो मुच्यते स्तुत्वा शङ्करस्य प्रसादतः शङ्करस्य प्रसादतः इति श्री ब्रह्मवैवर्ते महापुराणे श्रीकृष्णजन्मखण्डे हिमालयकृत शिवस्तोत्रं सम्पूर्णम्। हिमालय उवाच त्वं ब्रह्मा सृष्टिकर्ता च त्वं विष्णुः परिपालकः त्वं शिवः शिवदोऽनन्तः सर्वसंहारकारकः त्वमीश्वरो गुणातीतो ज्योतिरूपः सनातनः
प्रकृतः प्रकृतीशश्च प्राकृतः प्रकृतेपरः नानारूपविधातात्मं भक्तानां जानहेतवे येषु रूपेषु यत्रीति तत्तद्रूपं विवर्षे च सूर्यास्त्वं सृष्टिजनकाधारः सर्वतेजसां सोमस्त्वं सस्यपाता च सततं शीतरश्मिना वायुस्त्वं वरुणस्त्वं च त्वमग्निः सर्वदाहकः इन्द्रस्त्वं देवराजश्च काले मृत्युर्यमस्तथा मृत्युञ्जयो मृत्युमृत्युः कालकालो यमान्तकः वेदस्त्वं वेदकर्ता च वेदवेदाङ्गपारगः विदुषां जनकस्त्वं च विद्वांश्च विदुषां गुरुः मन्त्रस्त्वं हि जपस्त्वं हि तपस्त्वं तत्फलप्रदः वाक्त्वं वागददेवस्त्वं तत्कर्ता तद्गुरुः स्वयम् अहो सरस्वती बीजं कस्त्वां स्तोतुं महेश्वरः इत्येवमुक्त्वा शैलेन्द्रसस्तौ धृत्वा पदाम्बुजम् इत्येवमुक्त्वा शैलेन्द्रसस्तौ धृत्वा पदाम्बुजम् तदुवाच तमाबोध्य चावरुह्य वृषाच्छिवः स्तोत्रमेतन्महापुण्यं त्रिसंज्ञं यप्पटे नरः मुच्यते सर्वपापेभ्यो भयेभ्यश्च भवार्णवे अपुत्रो लभते पुत्रं मासमेकं पटेद्यदि भार्याहीनो लभे भार्या सुशीलां सुमनोहरम् चिरकालगतं वस्तु लभते सहसा ध्रुवं राज्यभ्रष्टो लभेत् राज्यं शङ्करस्य प्रसादतः कारागारे श्मशाने च शत्रुगस्तेति सङ्कटे गभीरेति जनाकीर्णे भग्नपूते विषादने रणमज्जे महाभीतौ हिंस्रजन्तु समन्विते सर्वतो मुच्यते स्तुत्वा शङ्करस्य प्रसादतः शङ्करस्य प्रसादतः इति श्रीब्रह्मवैवर्ते महापुराणे श्रीकृष्णजन्मखण्डे हिमालयकृतशिवस्तोत्रं सम्पूर्णम्।